उपकरणं नास्ति, यन्त्रं नास्ति, प्रेषणव्यवस्था नास्ति, कथमिदम् अस्मिन् देशे प्रचलति? किन्तु प्राचीनैः उक्तं क्रियासिद्धिः सत्त्वे भवति महतां नोपकरणे। संकल्पसत्त्वं यदि वर्तते तदानीं कार्यं प्रचलिष्यति। विवेकानन्द स्वामिनः यदा शिकागो नगरम् अगच्छन् शतमानात् पूर्वं तेषां कीदृशम् उपकरणमासीत्? धनं नास्ति, परिचिताः न सन्ति तस्मिन् देशे। एवमपि हिन्दुधर्मस्य श्रेष्ठतां विश्वस्मिन् अहं प्रकाशयिष्यामि इति सङ्कल्पेन स्वामिनः तत्र अगच्छन् तेषाम् आत्मशक्त्या समस्तमपि विश्वं तेषां पादारविन्दे पतितम्। तस्मात् कार्यस्य सिद्धिः कथं भवति इति चेत् मनुष्यस्य सङ्कल्पशक्त्या भवति। वरदराज अय्यङ्गार्याणां मनसि तादृशी सङ्कल्पशक्तिः आसीत्। तया शक्त्या ते पत्रिकां प्राचालयन्। दिने दिने समस्याः अहम् अपश्यम्। एकस्मिन् दिवसे मुद्रणयन्त्रमेव भग्नं भवति, अन्यस्मिन् दिवसे मशी, तत्र मुद्रणाय मशी अपेक्षिता सा न लभ्यते। एतादृश्यामपि स्थितौ एते महाशयाः तादृश्या निष्ठया पत्रिकां प्राचालयन्। प्रतिदिनमपि वार्तानां लेखनं, न केवलं वार्तानाम् अपि तु प्राचीनग्रन्थानां व्याख्यानमपि तैः कृतम्। तादृशी श्रद्धा न भवति चेत् लोके किमपि महत्कार्यं न सिद्ध्यति। तया शक्त्या तैः इयं पत्रिका प्रचालिता। न केवलं पत्रिकायाः प्रचालनं, संस्कृतभाषायाः प्राणरक्षणार्थम् आजीवनं व्रतं तैः स्वीकृतम्। बेङ्गळूरुनगर्याम् अहं स्मरामि संस्कृतसम्मेलनं। तस्मिन् सम्मेलने डॉक्टर वी राघवन, रमा चौधरी इति देशस्य नानाराज्येभ्यः समागताः विद्वांसः विदुष्यश्च तत्र व्यराजन्। तादृशसम्मेलने वरदराज अय्यङ्गार्येभ्यः यादृशं गौरवं समर्पितं तादृशम् अन्यस्मै कस्मै अपि न करोति। देशस्य सर्वे विद्वांसः तदा नागपुरात्, महाराष्ट्रस्य नागपुरात् श्रीधरभास्कर वर्णेकर इति सः संस्कृतप्राध्यापकः आगतः आसीत्। ते सर्वेपि प्रथमवन्दनां वरदराज अय्यङ्गार्येभ्यः समर्पयन्ति। किमर्थं? स्वार्थं विना संस्कृतस्य सेवा तेन महोदयेन कृता। वयमपि सेवां कुर्मः, मासस्य अन्ते वेतनं लभ्यते इति कृत्वा सेवां कुर्मः, किन्तु स्वयं स्वधनं व्ययीकृत्य एतादृशीं सेवां संस्कृतवरिवस्यां सः कृतवान्। अत एव केन्द्रसर्वकारः आकाशवाणी समितौ तेषां सदस्यत्वं प्राकल्पयत्। तत्र सदस्यत्वेन गताः प्रयाचनाम् अकुर्वन्। आकाशवाण्यां संस्कृतवार्ता प्रसारणीया इति। संस्कृतवार्तां प्रसारयामः चेत् कः शृणोति इति अधिकारिणां प्रश्नः। न, अवश्यम् आरम्भणीयम्।
अन्यथा मम सदस्यत्वमेव मास्तु इति वरदराजेन्द्रार्याणाम् आग्रहः। अतः तदानीं कर्णाटकदेशस्य सरोजिनी महिषी इति मन्त्रिणी आसीत्, सा अपि तेषाम् उपदेशं श्रुत्वा आरभ्यतां, ततः द्रक्ष्यामः इति। किन्तु यदा आकाशवाण्यां संस्कृतवार्ता प्रसारिता तदा तस्मै कार्यालयाय शतशोथसहस्रशः पत्राणि प्रपञ्चस्य नानादेशेभ्यः तावन्ति पत्राणि आगतानि। तदानीं तत्रत्यः निर्देशकः अवदत्, फॉर नो अदर प्रोग्राम वी हैव रिसीव्ड सो मच ऑफ पब्लिक सपोर्ट। भारत देशस्य जनानां रक्ते सर्वासु धमनीषु संस्कृत प्रेम निगूहितं वर्तते। वयं संस्कृतं न जानीमः, संस्कृतं क्लिष्टं, संस्कृतं कष्टम् इति सर्वे वदन्ति, किन्तु यदा संस्कृतभाषायां भाषामहे तदा सर्वेपि शृण्वन्ति, सत्यम् इदं ज्ञायते इति वदन्ति। अतः संस्कृतभाषा वार्ताप्रसारः तत्र यशस्वी अभवत्। एतादृशी सेवा कृता वरदराजेन्द्रार्येण। तदनन्तरम् अत्रैव संस्कृतपाठशालायाम् एकेन मनुष्येण संस्कृतसम्मेलनम् आयोजितम्। न विश्वविद्यालयेन, न सर्वकारेण, न संस्थया, अपितु सुधर्मा नाम्ना एकेन मनुष्येण संस्कृतसम्मेलनम् आयोजितं। तदानीं कविगोष्ठी, विद्वद्गोष्ठी, महिलागोष्ठी इति सर्वमपि तदानीं समापनम्। तादृशं कार्यम् इदानीं भारतदेशे 1969 वर्षे इन् 1970 भारतदेशे 100,00,00,000 जनाः आसन्, किन्तु एकः वरदराजेन्द्रार्यः अन्येन केनापि अकृतं तादृशं कार्यम् असाधयत्। अन्यः को वा कृतवान् वदन्तु। लोके सर्वेषु सन्दर्भेषु स्पर्धा वर्तते। यू स्टार्ट एनीथिंग, देयर इज कॉम्पिटिशन, बट फॉर दिस संस्कृत न्यूज़पेपर देयर इज नो कॉम्पिटिटर, because here you do not have money, you have to spend your money. धनं व्ययितं, रक्तं व्ययितं, प्रायशः सुधर्मायाः भारः वरदराजेन्द्रार्याणां स्कन्धे यदि न भविष्यत् तर्हि सः 10 वा 15 वा अधिकानि वर्षाणि अत्र अजीविष्यत्। तादृशः त्यागः तेन कृतः। त्यागेनैके अमृतत्वमानुषम्। एवं प्रचलन्त्यां सुधर्मायां दुर्दैवात् अथवा कालस्य महिम्ना वरदराजेन्द्रार्याः इमं लोकम् अत्यजन्। तदानीम् अस्माभिः चिन्तितम्, इदं सर्वमपि एकपात्र अभिनयः, एकेन मनुष्येन क्रियमाणः अभिनयः। सः मनुष्यः यदा नास्ति तदानीं सुधर्मापि अस्तं गच्छति इति अस्माभिः चिन्तितं। किन्तु वरदराजेन्द्रार्याः सुपुत्रे सम्पत्कुमारे तादृशीं श्रद्धां कल्पितवन्तः यत् तेन सुपुत्रेण इमां पत्रिकाम् अहमपि यावच्छक्ति यावज्जीवं चालयिष्यामि इति
तस्मिन् विश्वासः उत्पादितः। अतः सम्पत्कुमारः ततः आरभ्य इमां पत्रिकां प्रचालयति। बहुभिः अत्र किञ्चित् साहाय्यं कृतं। पुरा इन्द्रकुमार गुजराल इति सर्वकारे मन्त्री आसीत्। तस्य काले अन्यान् सर्वान् नियमान् भङ्क्त्वा अस्यै पत्रिकायै विज्ञापिकाः अड्वर्टैस्मेण्ट्स् इति केन्द्रसर्वकारेण दीयन्ते स्म। अस्तं विना अन्यः कोऽपि तादृशं सत्कार्यं न कृतवान्। तदनन्तरं सम्पत्कुमारस्य काले इयं पत्रिका नूतनं स्वरूपं प्रापत्। तत्र पूर्वम् अक्षराणां योजनम् अङ्गुल्या एकैकमपि अक्षरं तत्र योजनीयं, तादृशी पद्धतिः आसीत्। तदनन्तरं विज्ञानस्य प्रगत्या नूतनानि यन्त्राणि आगतानि। तादृशानि यन्त्राणि उपयुज्य यथा पत्रिका सुलभतया प्रकाशिता भवेत् तथा प्रयत्नः कृतः। किन्तु पुरुषस्य सङ्कल्पः सत्कार्यं कर्तुं दृढः भवतु नाम, किन्तु तस्य पत्नी यदि विघ्नम् आचरति किमपि लोके न स्यात्। सम्पत्कुमारस्य भगवदनुग्रहः अस्ति। अतः कारणात् धर्मपत्नी पतिव्रता सर्वदा हसन्मुखी मधुरभाषिणी जयलक्ष्मी तं वरयामास। अतः कारणात् सम्पत्कुमारस्य चतुर्भुजाः चतस्रः भुजाः। जयलक्ष्म्याः यन्त्रचालननैपुण्यं तावद् वर्तते यत् सम्पत्कुमारः पत्रिकायाः अन्यानि कर्तव्यानि पश्यति, किन्तु तत्र अक्षरयोजनादिकं यन्त्रेण यत् करणीयं तत्सर्वमपि जयलक्ष्मीः एव करोति। अनयोः नाम्नोः तस्य नाम्नि सम्पत् इति वर्तते, तस्याः नाम्नि लक्ष्मीः इति वर्तते, किन्तु सुधर्मायां तादृशधनसमृद्धिः तु नास्ति। एतदेव अस्माकं मनः तुदति। यदि लक्ष्म्याः अनुग्रहः स्यात् तदानीं पत्रिकायाः आकारविशेषः वर्धेत, सौन्दर्यमपि वर्धयितुं शक्यं। तादृशी स्थितिः कदाचित् आगमिष्यति इति अस्माकं सर्वेषामपि आशा वर्तते। तत्र सम्पत्कुमारस्य कार्यनिर्वहणे बहवः विघ्नाः जाताः। तस्य आरोग्यं भग्नमासीत्, हृदये दौर्बल्यं, किन्तु तादृशेषु सङ्कटक्षणेष्वपि जयलक्ष्मीः तत्सर्वमपि स्वशक्त्या निर्वहन्ति। पत्रिकायाः प्रसारेपि विघ्नः यथा न स्यात् तथा पश्यन्ति, एतत् सर्वमपि करोति। ताभ्यां दम्पतिभ्याम् अस्माकं सहस्रं नमांसि समर्पयामि। एतादृशौ दम्पती समग्रे देशे, प्रायशः समग्रे प्रपञ्चे अन्यत्र न दृश्येते न लभ्येते। अनयोः प्रयत्नेन संस्कृतभाषा इदानीमपि जीवति, इदानीमपि वर्धते।
वर्षद्वयात् प्राक् केन्द्रसर्वकारः किञ्चित् धनसाहाय्यम् अकरोत्। ततश्च एकदा ये स्वयं संस्कृतक्षेत्रे अध्यापकाः प्राध्यापकाः वा न सन्ति किन्तु संस्कृतसेवां कुर्वन्ति तादृशेभ्यः प्रशस्तिः दातव्या इति तस्मै प्रशस्तिम् अददात् सर्वकारः। एतदर्थं भारतसर्वकाराय वयं कृतज्ञतां समर्पयामः। वर्तते पत्रिकायाः प्रतिदिनमपि समस्या। अस्माभिः देशस्य नानाभागेभ्यः पत्रिका प्रेषणीया। सर्वे ग्राहकाः कर्नाटकराज्ये न सन्ति, केचन वर्तन्ते तमिळ्नाडुप्रदेशे, अन्ये वर्तन्ते आन्ध्रप्रदेशे, अन्ये वर्तन्ते असमप्रदेशे। भारतदेशस्य सर्वेषु राज्येषु अस्माकं ग्राहकाः सन्ति, त्रिचतुराः पञ्चशाः वा। तथापि तत्र प्रतिदिनं पत्रिका प्रेषणीया। तत्र कीदृश्याः समस्याः भवन्ति। उत्तरप्रदेशे कश्चन ग्राहकः पत्रिका नियतसमये न लभ्यते इति न्यायालये व्यवहारं कृतवान्। तादृश्याः समस्याः अपि सम्पत्कुमारेण धीरतया सम्मुखीकृताः। प्रेषणव्यवस्था पोस्टल तत्र अधिकारिणः एकदा पत्रिकायाः भारः 75 ग्रामेभ्यः न्यूनः स्यात् इति तेषां नियमः। इट् शुड् बि लेस् देन् 75 ग्राम्स्। कदाचन यत् पत्रं क्रीतं तत् पत्रं स्थूलं वर्तते, तस्मात् तस्य भारः एकस्मिन् दिवसे अधिकः जातः। अतः 15,000 रूप्यकाणि फैन् इति, not so fine actually, but they have levied 15,000 rupees fine on Sudhar. एकदा मुद्रणयन्त्रस्य भङ्गः जातः, तस्य समीकरणाय बेङ्गळूरुतः निपुणः आगच्छेत्। सः वदति एकदा अत्र आगमनाय 25,000 रूप्यकाणि अपेक्षितानि। इयं पत्रिका ज्ञाने श्रीमती किन्तु द्रव्ये न श्रीमती। कथं वा एतादृशीं हानिं विक्रुयात् इति प्रश्नः। अतः एतादृशत्यागेन संस्कृतभाषायाः रक्षायै, संस्कृतभाषायाः प्रसाराय यौ दम्पती श्रमं कृतवन्तौ तयोः अभिज्ञानं कृत्वा केन्द्रसर्वकारः पद्मश्री प्रशस्तिम् अस्मिन् वर्षे अदात्। अस्याः वार्तायाः श्रवणेन भारतदेशस्य सर्वेपि संस्कृतज्ञाः हर्षभरिताः। किं कारणमिति चेत् संस्कृतपण्डितानां संस्कृतज्ञानां विषये कस्य वा अवधानं वर्तते, को वा पश्यति इत्येव प्रश्नः। तथापि तत्र पद्मप्रशस्तीनां नानानामानि भवन्ति। एतेभ्यः एव देयम् इति निर्णयः प्रधानमन्त्रिणा स्वयं क्रियते।
सः प्रधानमन्त्री अपि सुधर्मायाः नाम जानाति, सम्पत्कुमारं न जानाति इति। वस्तुतः दैवानुग्रह एव। सम्पत्कुमार बलदेव वरदराजय्यङ्गार्याणामपि सम्पत्कुमारस्यापि श्रीमद्वेदान्तदेशिकेषु तादृशी भक्तिः अस्ति। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि इति श्लोकं प्रतिदिनम् अयं पठति। तेषां वेदान्तदेशिकानाम् अनुग्रहेण इयं प्रशस्तिः अत्र आगता इति वयं भावयामः। यदि अर्हता गण्यते तर्हि प्रथमस्थानं लभ्यते एताभ्यां दम्पतिभ्यां। श्रीवैष्णवसम्प्रदाये श्रिया सहित एव नारायणः पूज्यते। दम्पती दैवतं नः इति वेदान्तदेशिकाः वदन्ति। तादृशनियमानुसारेण केन्द्रसर्वकारोपि पूर्वं कदापि एवं नाभवत्, पुनः भविष्यति वा न वा न जानीमः, किन्तु दम्पतिभ्यां सहैव इमां प्रशस्तिं प्रदाय विक्रमं स्थापितवान्। इट् इस् अ रिकार्ड। They have not heard. Many people have received greater awards. P.V. Kane, he received the Bharata Ratna. Even though being a Sanskrit scholar, he received Bharata Ratna, P.V. Kane. That is true. But for the first time, the couple have received this Padma Shri award. This is great matter of satisfaction, exhilaration, enjoyment for all the Sanskritists. ಈ ರೀತಿಯಾದ ಸಂಭ್ರಮ, ಸಡಗರ, ಉಲ್ಲಾಸ, ಉತ್ಸಾಹ ನಮ್ಮ ಜೀವನದಲ್ಲಿ ಹಿಂದೆ ಎಂದೂ ಕೂಡ ನಾವು ಅನುಭವಿಸಿರಲಿಲ್ಲ. ಈ ರೀತಿಯಾದ ಸಂಸ್ಕೃತ ಪತ್ರಿಕೆಯನ್ನು ನಡೆಸ್ತಾ ಇರ್ತಕ್ಕಂಥ ದಂಪತಿಗಳಿಗೆ ನಮ್ಮ ಕೇಂದ್ರ ಸರ್ಕಾರ ಇಂಥ ಒಂದು ದೊಡ್ಡ ಪ್ರಶಸ್ತಿಯನ್ನು ಕೊಟ್ಟಿದ್ದಲ್ಲ ಅಂತೇಳಿ ಅತ್ಯಂತವಾದ ಹರ್ಷವನ್ನು ಅನುಭವಿಸ್ತಾ ಇದ್ದೀರಿ. ಈ ಒಂದು ಹರ್ಷವನ್ನು ಅನುಭವಿಸೋದಕ್ಕೆ, ಹಂಚಿಕೊಳ್ಳೋದಕ್ಕೆ ನೀವೆಲ್ಲರೂ ಬಂದಿದ್ದೀರಿ ಅಂತೇಳಿ ನಿಮ್ಮೆಲ್ಲರಿಗೂ ಕೂಡ ನಮ್ಮ ಸಹಸ್ರ ವಂದನೆಗಳನ್ನು ಸಮರ್ಪಿಸಿ ನನ್ನ ಮಾತನ್ನು ಮುಗಿಸ್ತಾ ಇದ್ದೀನಿ. ನಮಸ್ಕಾರ. ಅಭಿನಂದನಾ ಭಾಷಣ ಮಾಡಿದಂತಹ ಡಾಕ್ಟರ್ ಎಚ್ ವಿ ನಾಗರಾಜರವರಿಗೆ ಪರಂಪರೆ ಸಂಸ್ಥೆಯ ಪರವಾಗಿ ಅಭಿನಂದನೆ.